दृष्ट्वा तु पाण्डवानेकं देवनां दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत् स्वाहाय नमो भगवते वासुदेवाय परस्य मे वातरूपाणि सदसूतोऽस्त्रदान् पाण्डुपुत्राणाम् आचार्यमादिं च मां देवनां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरामहेश्वरसमाये युधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीरवान् पुरुषत्कुन्तिभोजश्च सेव्यश्च नरपुङ्गवः दृष्टकेतुश्चेकितानः काशीराजश्च वीरवान् पुरुषत्कुन्तिभोजश्च सेव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमौदाश्च वीरवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकन्दरशिष्टाय तन्निबोधद्योतमा नायकागमसैन्यस्य रम्यागन्धान् प्रमेमिति भवान् भीष्मश्च कर्णश्च कृपश्च समृतिञ्जय अश्वत्थामादिकर्णश्च सौमदत्ते च दैवतः अन्ये भावासुरा मदर्थे तप्तजीविता नानायत्रभारार्धर्मे युद्धविशारदाः पर्याप्तम् बलं भीष्माविरक्षितम् पर्याप्तम् तेषां बलं भीमाविरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेवाविरक्षन्तो भवन्तः पर्व एव हि तस्य सन्धानम् गुरो विद्यापितामहः शृङ्गनाथं विनद्यवते सङ्गान् धर्मो प्रतापवान् तथा सङ्घाश्च प्रणवानकगोमुखा साधैवाभ्यानन्ता श्रद्धातुमुरोऽभवत् स्थितौ माधव पाण्डवश्चैव दिव्यो गङ्गो प्रजन्मतो ऋषिकेशो देवदत्तं धनञ्जय और्णं निगमो महासङ्गं भीमकर्मा विबोधय अनन्तरं राजा कुन्ती पुत्रो दृष्टिरा नकुलाचा देवश्च राष्ट्रश्च परमेशास्कन्धे च महारथः दृष्टदम्नारायणश्च घातकेश्च पराजितः द्रुपदोद्रौपदेयाश्च शतवशप्रतिदेवते सौभद्रश्च महाबाहो सङ्गान् धर्मो प्रतापः सभो सौदातराक्षाणां हृदयानिधाय धाश्च प्रतिविंशैव तुमुलोभ्यन्नादयन् शस्त्र संपादे धनुर्धम्य पांडव